दृसाद्रागीयस्य दृसाद्रागीयस्य दरदलितनीलोत्पलरुचा दरदलितनीलोत्पलरुचा दवीयां संदीनं दवीयां संदीनं स्नपय कृपया मामपि शिवें स्नपय कृपया मामपि शिवेम् अनेनायं धन्यो अनेनायं धन्यो भवति न च ते हानिरियत भवति न च ते हानिरियत वने वा हर्म्येवा वने वा हर्म्येवा समकरनिपातो हिमकरहं समकर निपातो हिमकरः दृसाद्रागीयस्यां दरदलितनीलोत्पलरुचा दवीयां संदीनं स्नपय कृपया मामपि शिवेम् अनेनायं धन्यो भवति न च ते हानिरियत वने वा हर्म्येवा समकरनिपातो हिमकरः